आपन्नः संसृतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यं बिभेति स्वयंभवः। सत्रयाग प्रसंगे तत्र संप्राप्तं सूतपुराणिकं शौनकाद्याः दृष्ट्वा तं च स्वागतीकृत्य तस्मात् भागवतं श्रोतुकामाः एवं अभिप्रेयुः। सर्वेऽपि जीवाः घोरमिमं संसारम् आपद्य तातप्यन्ते, तेऽपि यदि भगवतः नाम बह्वभ्यासात् विवशाः गृह्णन्ते सद्यः एव तस्मात् संसारात् विमुच्येरन्। अपि च यं संसारतापहरं हरिं दृष्ट्वा स्वयं भवः संसारः अथवा अहंकाररूपेण सर्वानस्मान् यः बध्नाति तादृशः रुद्रः वा बेभयीति। अतः सर्वैरपि मोक्षं प्राप्तुकामैः भगवन्नामैव स्मृयेत, तेनैव नामस्मरणेन मुक्तिरपि लभ्येत। यद्यपि संसारम् आपन्नाः सर्वेऽपि जीवाः भगवतः नाम गृहीतुं न प्रभवन्ति, संसारस्य कष्टविशेषैः तादप्यमानानां तेषां स्मरणमेव भगवन्नाम्नः नैव भवितुमर्हति। तथापि मतिमान् नरः भगवन्नामस्मरणे यतेतैव यदुक्तं पुराणान्तरे शारीराद्वाचिकाभ्यासः वाचिकान् मानसो भवेत्, मानसाद् द्वेषान्मुच्येन् नान्यथा मुक्तिरिष्यते इति भागवत तात्पर्ये उद्धृते। भगवतः नाम विवशः उच्चारयितुं नरः तदैव प्रभवति यदा सः शारीरिकम् अभ्यासं तत्परिणामरूपं वाचिकमभ्यासं च महता प्रयत्नेन कुर्यात्। एवं च निरन्तरं हरिनामस्मरणरूपान् मानसाभ्यासात् विवशः शरीरादि बाह्य विषयवशः न भवति अयं साधकः। शारीरः अभ्यासस्तु विष्णुसेवारूपः अभ्यासः, नित्य नैमित्तिकादिरूपः हरिगुरु सेवादिरूपश्च। तेनैव वाचिकाभ्यासः अध्ययन व्याख्यानादिरूपः अपि साध्यः भवति। यदुक्तं कर्मणा ज्ञानमातनोति ज्ञानेन अमृते भवति इति। एवं च शारीरिकाभ्यास एव कर्म इति शास्त्रेषु गीयते। तेन च शारीरिकाभ्यासात् कृतात् वाचिकाभ्यासम् अध्ययन व्याख्यानादिरूपं कर्तुं साधकः शक्नोति। एतदेव च अध्ययन व्याख्यानादिरूपं ज्ञानस्य साधनम् इति उपनिषत्सु विधीयते। आत्मा वा अरे द्रष्टव्यः श्रोतव्यो मन्तव्यो निदिध्यासितव्यः इति।
आत्मा परमात्मा खलु द्रष्टव्यः तदर्थं यावदज्ञानं वर्तते तावत् शृणुयात् अपि च मनुयात् ध्यायेच्च भगवतः रूपं गायत्र्यादि मन्त्रैः एतैः ज्ञानसाधनैः प्राप्तेन परोक्षज्ञानं तदनन्तरं मानसापरोक्षज्ञानं तदनन्तरमेव स्वरूपापरोक्षज्ञानं ततश्च मुक्तिः साध्यते। एवं च वाचिकाभ्यासात् विष्णुसेवारूपात् शारीरिक अभ्यासात् विष्णुसेवारूपात् वाचिकाभ्यासः अध्ययनव्याख्यानादिरूपः भवति तदनन्तरमेव मानसाभ्यासः भवति निरन्तर हरिस्मरणरूपः। तेन च मानसाभ्यासात् विवशः विषयादिरूप पराधीनतारहितः मुक्तिं लभते। हरिनाम उच्चारणं च अर्थानुसन्धानपूर्वकमेव उच्चारणं ततएव अस्मात् संसारात् सद्यः विमुच्यते। एवं च समग्रस्य भागवतस्य प्रवचनं श्रवणं च मुक्तिं ददाति साधकेभ्यः। अतः तत्र भवान् भागवतमेव श्रावयतु सर्वान् अस्मान् इति शौनकाद्याः प्रार्थयामासुः।